अथ षष्ठी विभक्तिः। षष्ठी शेषे कारकप्रातिपदिकार्थव्यतिरिक्तः स्वस्वामिभावादिसम्बन्धः शेषः। तत्र षष्ठी स्यात् राज्ञः पुरुषः कर्मादीनाम् अपि सम्बन्धमात्रविवक्षायां षष्ठ्येव सतां गतं। सर्पिषो जानीते मातुः स्मरति एधोदकस्योपस्कुरुते भजे शम्भोश्चरणयोः फलानां तृप्तः। षष्ठी हेतुप्रयोगे हेतुशब्दप्रयोगे हेतौ द्योत्ये षष्ठी स्यात् अन्नस्य हेतोर्वसति। सर्वनाम्नस्तृतीया च सर्वनाम्नो हेतुशब्दस्य च प्रयोगे हेतौ द्योत्ये तृतीया स्यात् षष्ठी च। केन हेतुना वसति कस्य हेतोः निमित्तपर्यायप्रयोगे सर्वासां प्रायदर्शनम्। किं निमित्तं वसति केन निमित्तेन कस्मै निमित्ताय इत्यादि। एवं किं कारणं को हेतुः किं प्रयोजनम् इत्यादि। प्रायग्रहणात् असर्वनाम्नः प्रथमा द्वितीये नस्तः ज्ञानेन निमित्तेन हरिः सेव्यः ज्ञानाय निमित्ताय इत्यादि। षष्ठ्यतसर्थप्रत्ययेन एतद्योगे षष्ठी स्यात् दिक्शब्द इति पञ्चम्या अपवादः। ग्रामस्य दक्षिणतः पुरः पुरस्तात् उपरि उपरिष्टात् एनपा द्वितीया एनबन्तेन योगे द्वितीया स्यात्। एनपा इति योगविभागात् षष्ठ्यपि दक्षिणेन ग्रामं ग्रामस्य वा एवं उत्तरेण दूरान्तिकार्थैः षष्ठ्यन्यतरस्याम् एतैर्योगे षष्ठी स्यात् पञ्चमी च। दूरं निकटं ग्रामस्य ग्रामाद्वा ज्ञो विदर्थस्य करणे जानातेरज्ञानार्थस्य करणे शेषत्वेन विवक्षिते षष्ठी स्यात्। जानातेरज्ञानार्थस्य करणे शेषत्वेन विवक्षिते षष्ठी स्यात्। सर्पिषो ज्ञानम् अधिगर्थदयेषां कर्मणि येषां कर्मणि शेषे षष्ठी स्यात्। मातुः स्मरणं सर्पिषो दयनम् ईशनं वा क्रियः प्रतियत्ने क्रियः कर्मणि शेषे षष्ठी स्यात् गुणाधाने। एधोदकस्योपस्करणं रुजार्थानां भाववचनानाम् अज्वरेः भावकर्तृकाणां ज्वरिवर्जितानां रुजार्थानां कर्मणि शेषे षष्ठी स्यात्। चौरस्य रोगस्य रुजा अज्वरिसन्ताप्योरिति वाच्यम्। रोगस्य चौरज्वरः चौरसन्तापो वा रोगकर्तृकं चौरसम्बन्धिज्वरादिकमित्यर्थः। आशिषिनाथः आशीर् नाथतेः कर्मणि शेषे षष्ठी स्यात्। आशिरर्थस्य नाथतेः शेषे कर्मणि षष्ठी स्यात्। सर्पिषो नाथनम् आशिषीति किं माणवकनाथनं तत्सम्बन्धिनी याच्या इत्यर्थः। जासि निप्रहणनाटक्राथपिशां हिंसायां
हिंसार्थानाम् येषां शेषे कर्मणि षष्ठी स्यात् चौरस्य उज्जासनं निप्रौ संहतौ विपर्यस्तौ व्यस्तौ वा चौरस्य निप्रहणनं प्रणिहननं निहननं प्रहणनं वा नट अवस्कन्दने चुरादिः चौरस्य उन्नाटनं चौरस्य क्राथनं वृषलस्य पेषणं हिंसायां किं धानापेषणं व्यवधिपणोः समर्थयोः शेषे कर्मणि षष्ठी स्यात् द्यूते क्रयविक्रयव्यवहारे च अनयोस्तुल्यार्थता शतस्य व्यवहरणं पणनं वा समर्थयोः किं शलाकाव्यवहारः गणना इत्यर्थः ब्राह्मणपणनं स्तुतिरित्यर्थः दिवस्तदर्थस्य द्यूतार्थस्य क्रयविक्रयरूपव्यवहारार्थस्य च दिवः कर्मणि षष्ठी स्यात् शतस्य दीव्यते तदर्थस्य किं ब्राह्मणं दीव्यते स्तौतीत्यर्थः विभाषोपसर्गे पूर्वयोगापवादः शतस्य शतं वा प्रतिदीव्यति प्रेष्यब्रुवोर्हविषो देवता संप्रदाने अर्थे वर्तमानयोः प्रेष्यब्रुवोः कर्मणो हविर्विशेषस्य वाचकात् शब्दात् षष्ठी स्यात् अग्नये छागस्य हविषो वपाया मेधसः प्रेष्य अनुब्रूहि वा कृत्वोऽर्थप्रयोगे कालेऽधिकरणे कृत्वोऽर्थानां प्रयोगे कालवाचिन्यधिकरणे शेषे षष्ठी स्यात् पञ्चकृत्वोऽह्नो भोजनं द्विरह्नो भोजनं शेषे किं द्विरहन्यध्ययनं कर्तृकर्मणोः कृते कृद्योगे कर्तरिकर्मणि च षष्ठी स्यात् कृष्णस्य कृतिः जगतः कर्ता कृष्णः गुणकर्मणि वेश्यते नेता अश्वस्य सृग्नस्य सृग्नं वा कृति किं तद्धिते मा भूत् कृतपूर्वीकटम् उभयप्राप्तौ कर्मणि उभयोः प्राप्तिर्यस्मिन् कृति तत्र कर्मण्येव षष्ठी स्यात् आश्चर्यो गवां दोहो अगोपेन स्त्रीप्रत्ययोरककारयोर्न अयं नियमः भेदिका बिभेत्सा वा रुद्रस्य जगतः शेषे विभाषा स्त्रीप्रत्यय इत्येके विचित्रा जगतः कृतिर्हरेर्हरिणा वा केचिद् अविशेषेण विभाषाम् इच्छन्ति शब्दानाम् अनुशासनम् आचार्येण आचार्यस्य वा तस्य च वर्तमानार्थस्य तस्य योगे षष्ठी स्यात् न लोक इति निषेधस्यापवादः राज्ञां मतो बुद्धः पूजितो वा अधिकरणवाचिनश्च तस्य योगे षष्ठी स्यात् इदमेषाम् आसितं शयितं गतं भुक्तं वा न लोकाव्ययनिष्ठा खलर्थतृणाम् येषां प्रयोगे षष्ठी न स्यात् लादेशाः कुर्वन् कुर्वाणो वा सृष्टिं हरिः उः हरिं दिदृक्षुः अलङ्करिष्णुर्वा उक दैत्यान् घातुको हरिः कमेर् अनिषेधः
लक्ष्म्या कामुको हरिः अव्ययं जगत् सृष्ट्वा सुखं कर्तुं निष्ठा विष्णुना हता दैत्याः दैत्यान् हतवान् विष्णुः खलर्थः ईषत्करः प्रपञ्चो हरिणा तृन् इति प्रत्याहारः शत्रिशान् चाविति त्रिशब्दात् आरभ्य आत्रिनो नकारात् शानन् सोमं पवमानः चानश् आत्मानं मण्डयमानः क्षत्रि वेदम् अधीयन् तृन् कर्ता ब्राह्मणस्य कुर्वन् नरकस्य जिष्णुः अकेनोर्भविष्यदाधमर्ण्ययोः भविष्यति अकस्य भविष्यत् आधमर्ण्य आधमर्ण्यार्थेनश्च योगे षष्ठी न स्यात् भविष्यति अकस्य भविष्यत् आधमर्ण्यार्थेनश्च योगे चतुर्षष्ठी न स्यात् सतः पावकोऽवतरति व्रजं गामी शतं दायी कृत्यानां कर्तरि वा षष्ठी वा स्यात् मया मम वासेभ्यो हरिः कर्तरीति किं गेयो माणवकः साम्नां भव्यगेय इति कर्तरि यद्विधानात् अनभिहितं कर्म अत्र योगो विभज्यते कृत्यानाम् उभयप्राप्तौ इति न इति च अनुवर्तते तेन नेतव्या व्रजङ्गावः कृष्णेन ततः कर्तरि वा उक्तोऽर्थः तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्यां तुल्यार्थैर्योगे तृतीया वा स्यात् पक्षे षष्ठी तुल्यः सदृशः समो वा कृष्णस्य कृष्णेन वा अतुलोपमाभ्यां किं तुला उपमा वा कृष्णस्य नास्ति चतुर्थी चाशिष्यायुष्यमद्रभद्रकुशलसुखार्थहितैः एतैर्योगे चतुर्थी वा स्यात् पक्षे षष्ठी आशिषि आयुष्यं चिरञ्जीवितं कृष्णाय कृष्णस्य वा भूयात् एवं मद्रं भद्रं कुशलं निरामयं सुखं समर्थः प्रयोजनं हितं पथ्यं वा भूयात् आशिषि किं देवदत्तस्य आयुष्यम् अस्ति व्याख्यानात् सर्वत्र अर्थग्रहणं मद्रभद्रयोः पर्यायत्वात् अन्यतरो न पठनीयः इति षष्ठी। ॐ शान्तिः।